ब्राह्मण आदि हर गुरुचरण सन्निधो अस्तमान व्यवहारिका
ऋतुवासरस्यानां चित्तनक्षत्रयुक्तानां नक्षत्रे स्वपयोगे एवं गुणविशेषयानां स्वपदिनो आयुष्देवेन्द्रियस्यानां इति तदेव लग्नं सुदिनं तदेव तारावलं चन्द्रबलं तदेव विद्यावलं दैवबलं तदेव लक्ष्मीपदे यज्ञस्वरामे श्रीगुरभ्यो नमो नमः ॐ श्री महागणाधिपतये नमो नमः कवीनामुपवस्त्रवस्त्रवान् ज्येष्ठराजं ब्रह्मण ब्रह्मणानस्पदानस्वन्न रोदविश्चेरसादन ॐ श्री महागणाधिपतये नमः गङ्गनादक्षाय वक्रतुण्डाय हेरुम्बाय लम्बोदराय विघ्नराजाय मूषकवाहनाय मोदगास्ताय नमः प्रप्रथमाय महागणाधिपतये नमो नमः ॐ विघ्नविनायकाय स्यान् इति समस्त देवान देवता आकर्षणार्थम् इति घण्टारामं कुरु घण्टारामं तृप्त्यै नमो नमः समस्त देवान देवतस्यानां ॐ मम श्रीमान् गोत्रोद्भवस्य यजमानयजमानस्य वसिष्ठगोत्रोद्भवस्य भारगोपालवेङ्कटेश्वरराजुनामदेवस्य धाताद्रमपत्न्यस्यानां सत्यवतीनामदेवस्य पुत्रस्यानां दुर्गाप्रसादराजनामदेवस्य धाताद्रमपत्न्यस्यानां कृष्णवेणीनामदेवस्य सह कुटुम्बस्य श्रीमान् श्रीमात्रः श्रीमान् गोत्रोद्भवस्य यजमानयजमानस्य कौण्डिन्यस्गोत्रोद्भवस्य मूलमूलकृष्णराजनामदेवस्य धाताद्रमपत्न्यस्यानां त्रिवेणीनामदेवस्य पुत्रस्यानां कार्तिकपर्यन्तराजनामदेवस्य पुत्रस्यानां काव्यस्त्रीनामदेवस्य सह कुटुम्बस्य श्रीमान् श्रीमात्रः श्रीमान् गोत्रोद्भवस्य सह कुटुम्बस्य सकल उपचारपूर्वक तृप्त्यमपूर्वक नमस्कार अञ्जलि कृत्वा श्रीमान् श्रीमातरः पैडुपालगोत्रोद्भवस्य पुच्छिराजनामदेवस्य गङ्गाभवानीनामदेवस्य गायत्रीनामदेवस्य पवित्रानामदेवस्य मोहितानामदेवस्य राघवेन्द्रनामदेवस्य सह कुटुम्बस्य सद्बन्धुः सपरिवारसमेत आयुष्येवेन्द्रियाणां प्रतिष्ठते सह कुटुम्बस्यानां सद्बन्धुः सपरिवारसमेत सकल ऐश्वर्याभिवृद्ध्यस्तु सह कुटुम्बस्यानां सद्बन्धुः आयुष्येवेन्द्रियाणां प्रतिष्ठते सह कुटुम्बस्यानां क्षेमधैर्यविजयाभयधर्मार्थ काम्यमोक्ष चतुर्वेदफलपुरुषार्थ श्रीरामकरुणाकटाक्षवीक्षण मनोवाञ्छितानां बलसिद्धिरस्तु आयुष्येवेन्द्रियाणां प्रतिष्ठते ॐ ॐ तपो भोगेजनं भोगेतपं दस्तपतिप्रयज्ञ भर्गो देवस्य धीमहि दिव्योदयात् महांसाय धीमहि दिव्यहंसाय तन्महे तन्नो रुद्रप्रचोदयात् ईशानस्सदाशिव पद्मम्रिय पद्मास्ते पद्मदाराक्षे विश्वप्रिय विष्णुमनगोदय सिद्धिलक्ष्मी वरलक्ष्मी प्रसन्नस्यानां ॐ श्री महागणाधिपतये नमो नमः ॐ इति कलशस्थापनसुमुहूर्तकालेन कलशस्थापनसुमुहूर्तसमयेन सूर्यादेन लवादेन अत्यन्तनुकूलितस्यानाम् उत्तिष्ठन्तभूतप्रेतपिशाचनिवारणार्थं हेतोपमिवारके क्षेमविरोधे इति ब्रह्मकर्मसमानमे आयुतवेदस्यानां वेदो नु वेद आयुतनवान् भवति आवेदो नु वेद आयुतनवान् भवति इति कलशमुखे विष्णुकण्ठे मूलतन्त्रो शिरो ब्रह्ममध्यस्थागर सप्तदीपवसुधार ऋग्वेद अजुर्वेद सामवेद अधर्मवेद
ओम सुखाय नमो नमः ओम सुरासंपन्नाय नमो नमः ओम महे
ఆయ నమో నమః ఓ దివ్య గాయ నమో నమః ఓ మణిగంగన మేఘలాయ నమో నమః ఓం సమస్త దేవతా మొత్తమే నమో నమః ఓం సహ విష్ణువే నమో నమః ఓం సదో శిష్టాయ నమో నమః విగత కారణే నమో నమః విశ్వకృతే నమో నమః ఓం విశ్వరక్షకృతే నమో నమః ఓం కళ్యాణ పరమే నమో నమః ఓం ఉన్నత వేషాయ నమో నమః ఓం అపరిచితమే నమో నమః ఓం సమస్త జగతరాయ నమో నమః ఓం సర్వేశ్వర ప్రదాయ నమో నమః ఓం అక్కుతాచితాయ విఘ్న విశ్వేశ్వరాయ నమో నమః శ్రీలక్ష్మీనారాయణ ధ్యాన సావధానం
शास्त्र पित्र आचार्य गुरुदेवन कालेन गुरुदेवन समयेन इति शुभस्य शुभग्नं शीघ्रं द्रव्यमे नमः ॐ शतमानं भवति शतशायुष्मान् भव शतशायुष्येवेन्द्रिये शतपुरुषश्येवेन्द्रिये शतशायुष्येवेन्द्रियाणां प्रतिष्ठते सर्वे जना सुखिनो भवन्तु सन्मङ्गलां भवन्तु ॐ शान्ति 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 विश्वप्रिये विष्णुमनगोले सिद्धिरश्मे वरलक्ष्मे प्रसन्न इति पूजानां परिसमाप्तं द्रुव्यमे नमः पूजा परिसमाप्त अनन्तरं श्रीमहागणाधिपतये स्यानां मन्त्रहीनं शक्तिहीनं भक्तिहीनं प्रियाहीनं यज्ञे भोगनाधिप पूजा परिसमाप्तं